श्रीः श्रीविजयवल्ली समेत श्रीमहासुदर्शनपरब्रह्मणे नमः। श्रीसुदर्शनमङ्गलं कोटिसूर्यप्रकाशाय कुङ्कुमाङ्कितवक्षसे स्फुरद्भीतिसहस्रा सहस्राय मङ्गलम्। जयद्रथवधोद्युक्तां स्वामी सङ्कल्परूपिणे कोटिसूर्यप्रकाशाय तेजपुञ्जाय मङ्गलम्। अम्बरीषव्रतद्रोही धुर्वासो गर्वनाशिने स्वभक्तपरतन्त्राय ज्वालामालाय मङ्गलम्। शम्भरासुर साहस्र मायासूदनकारिणे बालप्रह्लादरक्षाय ज्वालामालाय मङ्गलम्। बाणाबाहुस्नुहीवनम् अच्छिद्रेक्षण उग्रनेमये कृतो अप्रतिरोधाय हेतिराजाय मङ्गलम्। उद्दिष्टसेवा विघ्नार्थ गजेन्द्रसुखहेतवे विद्वत्सप्रतिबन्धाय सहस्रायाय मङ्गलम्। क्षेत्रे कौरवपाशानां बिभ्रतनरकासुरं स्वामिकैङ्कर्यधुर्याय वज्रनाभाय मङ्गलम्। आहरन् वैदिकासुतान् तमो भूमस्खलद्गतेः मार्गप्रदिष्टेन विष्णु भूयस्वरक्षा स्वक्षाय मङ्गलम्। स्पुष्टिपालनसंहार क्रियाधार्याय शार्ङ्गिणे भोगैः कविभर्तुः मङ्गलं ते सुदर्शन। मूलप्रहरणाघात पराङ्कुशगरात्मताम् अपोढ्य हरेयुद्धे मानाधायास्तु मङ्गलम्। स्वामिनी नन्दसमासक्त शिशुपाला शिरश्छिदे सिद्धाय स्मृतिमात्रेण मङ्गलं श्रीप्रकारिणे। काशीराजसमायुक्त कृत्या विलयकारिणे काशीनगरदुग्रज वैष्णवाग्राय मङ्गलम्। सौभं च तत्त्वता साल्वं दारुक्राकचवद्विधां मध्ये विच्छयधयस्तस्मै मङ्गलं दहनात्मने। द्रोही द्रोणी प्रार्थितेन धत्ते अपितौ त्वयि शौरिणां स त्वं नाशकात् आधातुं परादृष्ट्याय मङ्गलम्। द्रौणी ब्रह्मस्त्रनिर्दग्ध मृतजात उत्तरासुतं यो अजीव्यतु पुनस्तस्मै सर्वसत्ताय मङ्गलम्। सोपासकपराधीन निखिल आत्मा क्रियाजुषे अतिवेलाधयाद्राय चक्रराजाय मङ्गलम्। श्रीसुदर्शनप्रपतिः। सहस्रादित्यसङ्काशं सहस्रवदनं परं सहस्रदोरसहस्रारं प्रबदेहं सुदर्शनम्। रणकिङ्किणिजालेन राक्षसघ्नं महद्भुतं व्याप्तकेशं विरूपाक्षं प्रबदेहं सुदर्शनम्। प्राकारसदृशं मन्त्रं वदन्तं शत्रुनिग्रहं भूषणे भूषितकरं प्रबदेहं सुदर्शनम्। पुष्करस्यां निर्देशं महामन्त्रेण सम्मतं शिवं प्रसन्नवदनं प्रबदेहं सुदर्शनम्। ओंकारभैरवं भीमं प्रणतातिहरं प्रियं सर्वपापप्रशमनं प्रबदेहं सुदर्शनम्। अनन्तहारकेयूर मुकुटान्ति विभूषितं सर्वरोगप्रशमनं प्रबदेहं सुदर्शनम्। सुदर्शन प्रपदनं प्रार्थ उत्थाय यः पठेत् कोटिजन्मकृतं पापं सर्वं सद्यो विनश्यति। इति श्री सुदर्शनप्रपतिः सम्पूर्णम्। अम्बरीष प्रोक्त सुदर्शन चक्रस्तुतिः। त्वामग्नि भगवान् सूर्यस्त्वं सोमज्योतिषां पतिः त्वामपस्त्वं क्षितिव्योमा वायुमात्रेन्द्रियाणि च। सुदर्शन नमस्तुभ्यं सहस्राच्युतप्रिया सर्वस्त्राघातीन् विप्राय स्वस्ति भूयायडस्पते। त्वं धर्मस्व अमृतं सत्यं त्वं यज्ञो अखिलयज्ञभृक् त्वं लोकपाल सर्वात्मा त्वं तेजा पौरुषं परं। नमसुनाभाकिल धर्मसेतवे हि अधर्मशीलासुरधूमकेतवे त्रैलोक्यगोपाय विशुद्धवर्चसे मनोजवाय अद्भुतकर्मणे गृणे। त्वतेजसा धर्ममयेन संहृतं तमप्रकाशास्त्रितो महात्मनां दुरत्ययस्ते महिमां गिरां पते त्वद्रूपमेतत् सदसत्परावरम्। यदा विशिष्टस्त्वम् अञ्जनेन वै बलं प्रविष्टो अजितदैत्यदानवं बाहुधरो वाङ्घ्रिशिरोधराणि वृग्णान अजस्रं प्रधेन विराजसे। सत्वं जगत्प्राणकल्प्रहारणये निरूपितः सर्वसहो गदाभृतं विप्रस्य चासम्मत्कुलदैवहेतवे विदेहि भद्रं तदनुग्रहीणः। इति श्रीमद्भागवते नवमस्कन्धे पञ्चमोऽध्याये अम्बरीषप्रोक्ता श्रीसुदर्शन चक्रस्तुतिः। अथ श्रीसुदर्शन अष्टोत्तरशतनामस्तोत्रम्। सुदर्शनचक्रराजा तेजोव्यूहमद्युतिः सहस्रबाहुदीप्ताङ्ग अरुणाक्ष प्रतापवान् अनेक आदित्य सङ्काश प्रोद्य ज्वालाभिरञ्जितः सौदामणि सहस्राभो मणिकुण्डलशोभितः पञ्चभूतमया रूप षड्गोणान्तरसंस्थितः। हरान्ताकरणो अद्भुतरोषभीषाणविग्रहः। हरिपानीलसत्पद्मविहारारमनोहरः। सारकारूप सर्वज्ञ सर्वलोक अर्चितप्रभः। चतुर्दशसहस्राः चतुर्वेदोमय अनघः। भक्तचन्द्रसज्योतिः भवरोगाविनाशनः। शेषात्मकमकारश्च रक्षसुरोगिषिताङ्गः। सर्वदैत्यग्रीवानाल विभद्रे महागजः। भीमदंष्ट्रज्वालाकारो भीमकर्म त्रिलोचनः। नीलवर्मानित्यसुखी निर्मलश्रीनिरञ्जनः। रक्तमाल्यभरधरो रक्तचन्दानरुषितः। रजगुणाकृतिशूरो रक्षकुलाय आत्मकः। नित्यक्षेमकरप्राज्ञां पाषाण्डजनकण्डनः। नारायणानुवृत्तिः नैगमान्तप्रकाशः। वलिनन्दनधोर्दण्ड कण्ठेन विजयी कृतः। मित्रभावी सर्वमयः तमो विद्वांसनो अव्ययः। रजसत्त्वतमोर्ध्वर्ति त्रिगुणात्मत्रिलोकधृत्। हरिमर्दिगुणोपोता अव्यया स्वरूपभाक्। परमात्मा परं ज्योति पञ्चाकृत्यपरायणः। ज्ञानशक्तिबलैश्वर्यवीर्यतेजप्रभामयः। सदसत्परमा वाङ्मयो वरदो अच्युतः। जीवो गुरुहंसरूपी पञ्चाशत् पीडरूपकः। मातृका मण्डलाध्यक्षो मधुध्वंसी मनोमयः। अनन्तो अनन्तरूपश्च क्रूरराज्ञाय तमो रविः। वृद्धिरूपश्चित्तसाक्षी सारोहंसाक्षरद्वयः। मन्त्रयन्त्रप्रभावज्ञो मन्त्रयन्तो मयो विभुः। सृष्टिक्रियास्पदशुद्धा आधारचक्ररूपकः। निरायुधो हि सम्भ्रम्भः सर्वयादुसमन्वितः। ओंकाररूपी पूर्णात्मा अहङ्कारासाध्यबन्धनाः। ह्रीङ्कारभूतगो भद्राः क्रोशाध्याकर्षः प्रभुः। ऐरङ्कावक्यप्रदो वाग्मी श्रीका ऐश्वर्यवर्धनः। क्लीङ्कारमोहनाकारः हुंस्पत्शंशोपभनाकृतिः। इन्द्र अर्चितो मनोवेगः धरणीभारनाशनाः। वीराराध्यो विश्वरूपो वैष्णवो विष्णुरूपकः। सत्यभूतः सत्यपरः सत्यधर्मानुशङ्कः। नारायणकृपाव्यूढः तेजश्चक्रसुदर्शनः। इति श्रीसुदर्शन अष्टोत्तरशतनाम स्तोत्रं सम्पूर्णम्। चक्रध्यानं तिर्यक् ज्वाला अग्निरूपं ज्वलति शिख उत्तरकेयूरबाहुं। पिङ्काक्षं दीप्तजिह्वं दशशतविलसत् तीक्ष्णधारात्रिरौद्रं। शार्ङ्खं चक्राब्जषट्कान् शरमुसलधरं सर्वशत्रुं दहन्तम्। षट्कोणभयन्तरस्थं रवणियुतनिभं चक्रराजं प्रसन्नम्। अथ श्री सुदर्शनगद्यम्। बहिरन्तस्तमश्चेदि ज्योतिर्वन्दे सुदर्शनम्। येन व्यहतसङ्कल्पं वस्तु लक्ष्मीधरं विदुः। जय जय श्री सुदर्शन ब्रह्मा। जय जय श्री सुदर्शन ब्रह्मा। महाचक्र भूपाल देवदेव सन्तता साहित्य सुधामाधुरी झरिधुरिन स्वान्त उल्लास रसिक कविजन निकर श्रवण मनोहारी गुणविग्धस्यन्दी सन्दोह सुन्दरमति विश्रानन परायण दिनश्रवत् कवलित शत्रुशरीर वैकल्य सन्दर्शनम् सञ्जात सम्मोद परम्परा कलित सम्पात्र सन्धर्भर्निर्झरिघ सम्पूजितार सञ्जयः प्रकशमननवितन्विद्रुम मलितमतिलङ्ग वेलित परिसरतरङ्गित ज्वाला षण्डमण्डित नेमि मण्डल निज नेम्याजल ज्वलधनन ज्वाला लीला विलास पल्लवित कोराकीत कुसुमित पलित मल्लिक मत्तलिक जाल वेतिक सल्लिक भल्लतकी पालातमाल साल प्रमुख विधि विचित्र दर्शन मण्डित वनज भुन्नदवदहन कर विलास वक्रज्वालाधर मण्डल परिमण्डित निखिल सलील निधि सचलित संभार सारम्भ परिरम्भर निपुणवना वडवानल घुमघुमित प्रभाववटला सदृश ज्वालानल कलाप निर्मार्याध विजुम्बमान विधि प्रतपा ताप प्रद्योत तापसमुद्रित त्रिभुवन त्राणपण्डितः परितः प्रवितलोलार्चिः पटलिल विस्पृष्टताष्टापदि रेखाचित्रितलम्बमान विलसत् पट्टशुकाङ्लिङ्गनः स्वार्लोक द्रुमशारीक प्रतिपट मधुरिपूलसत् स्वाहा दण्डविलग्नवैभवः कनकविरचित कमनीय शलाकवधूर्यमाणारव परपरालङ्कृत दिव्यविग्रह समाश्रित जनविषय विश्राणित कनकाहल कलाचितक मुक्ता चामरपीडिका कञ्चन वृन्दक कनक किरीट केयूर कर्णिक कुण्डल त्रिसर पञ्चसहार नीराङ्कुलीयक कनकोपवीत काञ्चीनूपुरगत चुरग सुरसुन्दरी सकाशः परिचारिक प्रमुखनेक वस्तुनिस्थूल ऐश्वर्यसम्पन्नः स्वकीयत तेजः पटलधिरसत्प्रचण्डकिरण मण्डलप्रचण्ड भुजदण्ड कण्टुककृत समय जलधर घोर घोषाटोपलोभरित गर्जनचल नाधीकरण निर्झारिपू वधुवैधव्य विधन सन्नद ज्वालामाल परिकृत गृहप्रतिकः प्रतिपक्षपक्ष विक्षोपदक्षः मधुरतर सरससुधारस परिवाह परिपूर्ण महत्तर सुधकारालवाल लसत्स्वकीय वपु कल्पायो निप्रवास सुमनः सम्पद्विसृतः। स्वाहा शाखासहस्रावृत्तिरसदवति व्योमानकसिद्धसीमः धिक्खमण्डलमण्डनायित बन्धुकप्रभापटल शुभ्रकण्ठितमण्डलमण्डित जलदर्शकल मेधुरज्वालावतंसः किङ्करीकृतशङ्करः ज्ञानशक्त्यादिगुणगणपरिसिद्धः सकलशत्रुविनाशकः। पावकपरितापित कनकारस रमणीयकर श्रेणी रञ्जित दशदिशः दवदनस्यावर्धिगतार ज्वालावालि प्रचण्ड प्रताप सुमनः सीमान्तिनी पक्षमलपङ्कित न्यञ्जल करसुदिन जलधर निरसन पटुतर किरणिराकरकारः अज्ञानतिमिर पटलजनित विचिन्तिताकार रजनिभञ्जन व्यञ्जनवैभवाः गृहनक्षत्र तारा कलर प्रकाशन प्रतारण निपुण प्रताप निखिल सुरवर निरपरिचरित चरण नयन युगल असुर प्रतापालन प्रतप्त चतुरानन शङ्कर पुरानन्द षड्ढानन प्रमुख विबुधगण परिविनित ज्वाला कलापः श्रुतितनिजसुत कण्ठिनतर कण्ठन खण्ड निरन्त निरसधृत धारहाति परम्परः स्वानल चञ्चन्यञ्चन् समञ्चन ज्वाला जिह्वा विक्वाल प्रतीक प्रतीत प्रभावः युद्ध सिद्धान्त सन्नद विबुधा सुरा प्रत्याय कालनलकल्प सहस्रपञ्चराः उत्करुणाव्रत धारा सम्प्लावित समाश्रित जनौघ सङ्घातः अदरीकृत सुधाकर पूर्णमण्डलयन्त्रितः विविध विचित्र प्रहरण मण्डित भुजमण्डल कृशान ज्वालावालि विलासोपाली तानः पङ्कजः निज नेमि विक्रम क्रामाक्रान्त चक्रवाचाचल प्रजलित भूचिक निष्पीडित शेषपणमण्डल प्रायण प्राणाखण्डित विविध विचित्र शेषास्त्र गर्भा सम्पन्नः रथचरणनायक पुरन्दर भय संहारक प्रत्यतीर्थमारन कलदण्डन भुजण्ड मण्डित मालिन नामधेय रक्षस गद प्रहरण सञ्चलित निर्व्यधापारामुख विनतनन्दन मांसालांस पीठाचासन वैकुण्ठ प्रयुक्त सर्वदेहा प्रभाव भङ्गीकृतरताङ्गतुरगं पदाति समाकीर्ण शत्रुधन्य विदलित पक्षविकीर्य रुचितधारा त्यक्तमुक्तापलं तुरतरङ्गपरम्परा संवलित सागर विहार कुतूहलः स्वकीय प्रभा पटल कवलित द्वादशादित्य तेज स्वकीय विक्रम सन्दर्शन रस सञ्झत्य दुर्वार कर्वा गर्भातारुण सुपर्व सुभट भुज स्फोटन सम्भूत घोरा कोष्ठोप भयङ्करं सङ्कारङ्का चतुरतर सञ्चारः ज्वाला जटाल प्रलय समय पावक प्रताप प्रभावम् सुरवर निकर निबिडितर विपिन निवलसन दहन चतुर स्वभाव स्वकीय यतो यशो वैभव धवलितवसीयः नक्रविक्रम क्रमाक्रान्त विद्याक्रम गजेन्द्र रक्षण निपुण व्यापारः निशिततर खड्गनिकृत शत्रुशरिकण्ड निरन्तरिरसध्ररक्तधारा परम्परः प्रकट सन्ध्यारागा समग्र स्वकीय विविध विचित्र विहारिण खण्डित किक सनिकुरम्भ प्रत्यातीत नक्ष समुन्मेष विजृम्भित मधुर सास्वाद सञ्झत समुल्लास विवश विबुध विलसिनि निशाङ्कहास कोलाहल प्रदर्शित शिशिरकरनिकर प्रथित महासङ्कर प्रवीण प्रत्यारीराज परम्परा विजय समासादित वीरलक्ष्मी विलासोपाललिता शारीरभावः अतिघोरभयङ्करमासुपनपरिपन्थित संहान निरसन समाधिगत निर्गल रुधिरं पललमिश्र प्रध्वंससनपटुतर मधुर बहुलदलदमन मधुरतर कुसुम स परिमलं घुमघुमित रुचिरविविधं। माला परिमण्डितो दण्ड कुण्डलितपिण्डिकखण्डितप्रचण्ड संवाधर्मदण्डमण्डलः। शोणिमणिद्रवसपक्षप्रभाव्यक्तानन्तरालः परिहसित विकसितशोककुसुमरागारुणा तरविग्रहखण्डितविपक्षराजा कठोरकाटा धवलिसुखनिरन्तर निर्यात रुधिरप्रवार विरचिता विरिक्ता रक्तावर्णाख्यधिष्ण्यः। रणशितिविचक्षणरक्षस्वापादपरीक्षितसालीक्षितवैलक्षणसाहस्रपक्ष सुरशन विशिताख्य प्रभाव स्वकीय ज्वाला विलास दृढीकृत प्रतिभटप्रयुक्त प्रहरण प्रतार घुम घुममयन घोरा गोष्ठोप विघटित भगवत्शोत्त निद्रा समुद संशोभन विचक्षण स्वकीय प्रणय समय जलधर घोष घोष विभीषण रक्षोपक्ष विशोभ समर्थन प्रचण्ड सञ्चाल भञ्जिक लसत्शेरुक शुण्णदेतेय सङ्घातः। सलिलनिधि सलिलविलय क्वसन समुदित ध्वनि विशुनित निरघल रसातल प्रयाण वैचित्र्य कुलाचल कूटातटविटापन रतन प्रकटित वसुधा मण्डललो दण्डगमन विलक्षण स्वासञ्चारित भुवन जन धुरित पटल विलयन पटिल माहात्म्या स्वाश्रित जन सुधासार निर्झधारा व्यापारः। निज दमन धृत सकल भुवन संरक्षण प्रख्यापित पाशपनित्रासं मुद्रित समुद्रः सनघरुरुदघ प्रकम्प प्रदानक त्रिजगनिन्द धानव विचित्र विनाशकरी प्राताप प्रभावः। निज कपीश किरण विभाव्याप्त सज्जगुप्त कुसुम बन्धुकुल प्रभार सुधाकार मण्डल पद्मारङ्गमणिषण्डर समा नक्षत्रगणा प्रकाशितकाश सञ्चारः। प्रतिभट परम्पराहित सात्कृत पाताल प्रवेश समय निज ज्वालावली लीलास विलास स्पन्दनाहिमान मुक्ताफलादीं रक्ताप्रचूर्ण निकुरम्भ शतगुणित पुलिकित जल जलनिदेः। हत रमण धनुज रमणी हृदयमदितर सातल सुभट संचार निर्सागल विनिर्गल रत्न पाव प्रभाव विकी वनिर्घीन तिमिर निकुरुष्व स्वकीय धारा घोरा विकटन शृण्ण नक्षत्रगण शशधवलक्षोधन भासित विजय विकरण धवल धघनि घन्त विपर परिखरः। निखिल जगज्जन्म रक्षा शिक्षापते खदीक्षः हार्दमार विज्ञानि रसन चतुरमिरपटल विघटन नपुट चटुल प्रदीप प्रतिमाः साहस्रः। त्रिभुवन भवन भाराभन निपुणमणि सम्भ सम्भ्रम सकार निराकललङ्कार प्रकटित निज पराक्रम समाक्रान्त सकल धिङ्क मण्डल यशोभितान धवलीकृत भुवनत्रयः। प्रचण्ड कूष्माण्ड खण्ड ज्वाला विलास नीलालमौलेः उद्दण्ड पञ्च पूर्वा गीर्वाण गर्वापहारकः चन्द्राधाराधार षट्कोणमध्यगः शङ्खचक्र गदा खड्ग शूलापाश वज्रकेट हलमुसल चापाबाण कुन्तापरशु दण्डनल प्रमुखानेकप्रहरणमण्डलं परिमण्डित प्रचण्डदोदण्डदोर्दण्डविलसत् श्रीमत् श्री महासुदर्शन चक्रदीशा नमो नमस्ते नमो नमस्ते। श्रीमत् श्री महासुदर्शन चक्राधीश नमो। नमस्ते नमो नमस्ते। इति सर्वज्ञचूडामणेः महानुभावस्य नारायणयतीश्वरमहादेशिकस्य कृतिषु श्रीसुदर्शनगद्यं सम्पूर्णम्। श्री विजयवलि सुदर्शनवलि समेत श्री महासुदर्शन परब्रह्मणे नमः। जय जय श्री सुदर्शना, जय जय श्री सुदर्शना, जय जय श्री सुदर्शना, जय जय श्री सुदर्शना।